श्रीगणेशाय नमः। अथ श्री शनि कवच विनियोगः। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, शं बीजं, वां शक्तिः, यं कीलकं, मम शनैश्चरकृत पीडा परिहारार्थे जपे विनियोगः। करन्यासः। शां अङ्गुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, श्रूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। शां हृदयाय नमः, श्रीं शिरसे स्वाहा, शूं शिखायै वषट्, शैं कवचाय हों, सौं नेत्रत्रयाय वषट्, सः अस्त्राय फट्। ध्यानं। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृद्धसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः, कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः, कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः, भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः, पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा, कटिं मे विकटः पातु ऊरू मे घोररूपवान्, जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः, गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः, सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः, अनुष्टुप् छन्दः, रां बीजं, नमः शक्तिः, स्वाहा कीलकं, राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धिप्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं शैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः, चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान्, नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम, जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः, भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ, पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः, कटिं मे विकटः पातु ऊरू मे सुरपूजितः, स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः, गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः, सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः। आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवच। ॐ अस्य श्री केतुकवच स्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महासुरः। ऊरू पातु महाशीर्षो जानुनी मेति कोपनः। पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत्। अथ श्री शनि कवचं विनियोगः। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृत पीडा परिहारार्थे जपे विनियोगः। करन्यासः शां अङ्गुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, शूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः शां हृदयाय नमः, सीं शिरसे स्वाहा, शूं शिखायै वषट्, शैं कवचाय हों, सौं नेत्रत्रयाय वषट्, सः अस्त्राय फट्। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृद्धसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु ऊरू मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच। स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीड़ा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं शैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतु कवच स्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीड़ा निवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत्। अथ श्री शनि कवचं विनियोगः। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृत पीड़ा परिहारार्थे जपे विनियोगः। करन्यासः शां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, शूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलकरपृष्ठाभ्यां नमः। अंगन्यासः शां हृदयाय नमः, सीं शिरसे स्वाहा, शूं शिखायै वषट्, शैं कवचाय हों, सौं नेत्रत्रयाय वषट्, सः अस्त्राय फट्। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृद्धसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीड़ा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनां शैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतु कवच स्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनां प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महासुरः। ऊरू पातु महाशीर्षो जानुनी मेति कोपनः। पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत्। अथ श्री शनि कवचं विनियोगः। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, शं बीजं, वां शक्तिः, यं कीलकं, मम शनैश्चरकृत पीडा परिहारार्थे जपे विनियोगः। करन्यासः। शां अङ्गुष्ठाभ्यां नमः, शीं तर्जनीभ्यां नमः, श्रूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। शां हृदयाय नमः, शीं शिरसे स्वाहा, शूं शिखायै वषट्, शैं कवचाय हों, सौं नेत्रत्रयाय वषट्, सः अस्त्राय फट्। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृद्धसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः, कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः, भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा, कटिं मे विकटः पातु ऊरू मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः, गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः, अनुष्टुप् छन्दः, रां बीजं, नमः शक्तिः, स्वाहा कीलकं, राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धिप्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं शैंहिकेयं करालास्यं लोकानामभयप्रदं। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः, चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम, जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः। भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ, पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः। कटिं मे विकटः पातु। ऊरू मे सुरपूजितः। स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः। सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतुकवच स्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महासुरः। ऊरू पातु महाशीर्षो जानुनी मेति कोपनः। पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भव। अथ श्री शनि कवचम् विनियोगः। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृत पीडा परिहारार्थे जपे विनियोगः। करन्यासः शां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, शूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलकरपृष्ठाभ्यां नमः। अंगन्यासः शां हृदयाय नमः, सीं शिरसे स्वाहा, शूं शिखायै वषट्, शैं कवचाय हों, सौं नेत्रत्रयाय वषट्, सः अस्त्राय फट्। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृद्धसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु ऊरू मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धिप्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं शैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतु कवच स्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भव। अथ श्री शनि कवचम् विनियोगः। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृत पीडा परिहारार्थे जपे विनियोगः। करन्यासः शां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, श्रूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः। सौं कनिष्ठिकाभ्यां नमः। सः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः शां हृदयाय नमः। श्रीं शिरसे स्वाहा। शूं शिखायै वषट्। शैं कवचाय हों। सौं नेत्रत्रयाय वषट्। सः अस्त्राय फट्। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृद्धसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धिप्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं शैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतु कवच स्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनां प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महासुरः। ऊरू पातु महाशीर्षो जानुनी मेति कोपनः। पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत्। अथ श्री शनि कवचं विनियोगः। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृत पीडा परिहारार्थे जपे विनियोगः। करन्यासः शां अङ्गुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, श्रूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः शां हृदयाय नमः, श्रीं शिरसे स्वाहा, शूं शिखायै वषट्, शैं कवचाय हों, सौं नेत्रत्रयाय वषट्, सः अस्त्राय फट्। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृद्धसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु ऊरू मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धिप्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं शैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतु कवच स्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री शनि कवचं विनियोगः। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृत पीडा परिहारार्थे जपे विनियोगः। करन्यासः शां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, श्रूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलकरपृष्ठाभ्यां नमः। अंगन्यासः शां हृदयाय नमः, सीं शिरसे स्वाहा, शूं शिखायै वषट्, शैं कवचाय हों, सौं नेत्रत्रयाय वषट्, सः अस्त्राय फट्। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृद्धसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु ऊरू मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धिप्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं शैंहिकेयं करालास्यं लोकानामभयप्रदं। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम। जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः। भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः। कटिं मे विकटः पातु ऊरू मे सुरपूजितः। स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः। सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतु कवच स्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः। पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः। पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महासुरः। ऊरू पातु महाशीर्षो जानुनी मेति कोपनः। पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री शनि कवचम् विनियोगः। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृत पीडा परिहारार्थे जपे विनियोगः। करन्यासः शां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, शूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलकरपृष्ठाभ्यां नमः। अंगन्यासः शां हृदयाय नमः, सीं शिरसे स्वाहा, शूं शिखायै वषट्, शैं कवचाय हों, सौं नेत्रत्रयाय वषट्, सः अस्त्राय फट्। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृद्धसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धिप्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं शैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतुकवच स्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महासुरः। ऊरू पातु महाशीर्षो जानुनी मेति कोपनः। पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत्। अथ श्री शनि कवचं विनियोगः। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृत पीडा परिहारार्थे जपे विनियोगः। करन्यासः शां अङ्गुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, शूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः शां हृदयाय नमः, सीं शिरसे स्वाहा, शूं शिखायै वषट्, शैं कवचाय हों, सौं नेत्रत्रयाय वषट्, सः अस्त्राय फट्। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृद्धसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु ऊरू मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः। स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धिप्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं शैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतु कवच स्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री शनि कवचम् विनियोगः। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृत पीडा परिहारार्थे जपे विनियोगः। करन्यासः शां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, शूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलकरपृष्ठाभ्यां नमः। अंगन्यासः शां हृदयाय नमः, सीं शिरसे स्वाहा, शूं शिखायै वषट्, शैं कवचाय हों, सौं नेत्रत्रयाय वषट्, सः अस्त्राय फट्। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं। ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृद्धसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमाम्। अथ कवचम्। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धिप्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं शैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतु कवच स्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु। मध्यं पातु महासुरः। ऊरू पातु महाशीर्षो जानुनी मेति कोपनः। पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत्।